अथ 50 सर्गः। अथोवाच महातेजा हरिराजो महाबलः किमियं व्यथिता सेना मूढवाते वनौर्जले। सुग्रीवस्य वचः श्रुत्वा वालिपुत्रोऽङ्गदो ब्रवीत् न त्वम् पश्यसि रामम् च लक्ष्मणम् च महारथम्। शरजालाचितौ वीरा बुभौ दशरथात्मजौ शरतल्पे महात्मानौ शयानौ रुधिरोक्षितौ। अथाब्रवीद्वानरेन्द्रः सुग्रीवः पुत्रमङ्गदम् नानिमित्तमिदम् मन्ये भवितव्यम् भयेन तु। विषण्णवदना ह्येते त्यक्तप्रहरणादिशः पलायन्तेऽत्र हरयस्त्रासादुत्फुल्ललोचनाः। अन्योन्यस्य न लज्जन्ते न निरीक्षन्ति पृष्ठतः। विप्रकर्षन्ति चान्योन्यम् पतितम् लङ्घयन्ति च। एतस्मिन्नन्तरे वीरो गदापाणिर्विभीषणः सुग्रीवम् वर्धयामास राघवम् च जयाशिषा। विभीषणम् च सुग्रीवो दृष्ट्वा वानरभीषणम् वृक्षराजम् महात्मानम् समीपस्थमुवाचः। विभीषणोऽयम् सम्प्राप्तोऽयम् दृष्ट्वा वानरर्षभाः द्रवन्त्यायतसन्त्रासा रावणात्मजशङ्कया। शीघ्रमेतान् सुसन्त्रस्तान् बहुधा विप्रधावितान् पर्यवस्थापयाख्याहि विभीषणमुपस्थितम्। सुग्रीवेणैव मुक्तस्तु जाम्बवान् वृक्षपार्थिवः वानरान् सान्त्वयामास सन्निवर्त्य प्रधावतः। ते निवृत्ताः पुनः सर्वे वानरास्त्यक्तसाध्वसाः। वृक्षराजवचः श्रुत्वा तम् च दृष्ट्वा विभीषणम् विभीषणस्तु रामस्य दृष्ट्वा गात्रम् शरैश्चितम्। लक्ष्मणस्य तु धर्मात्मा बभूव व्यथितस्तदा जलक्लिन्नेन हस्तेन तयोर्नेत्रे विमृज्य च शोकसम्पीडितमनारुरोध विललाप च। इमौ तौ सत्त्वसम्पन्नौ विक्रान्तौ प्रियसंयुगौ इमानवस्थाम् गमितौ राक्षसैः कूटयोधिभिः। भ्रातृपुत्रेण चैतेन दुष्पुत्रेण दुरात्मना राक्षस्या जिह्वया बुद्ध्या वञ्चिता वृजविक्रमौ। शरैरिमावलम् विद्धौ रुधिरेण समुक्षितौ वसुधायामिमौ सुप्तौ दृश्येते शल्यकाविव। ययोर्वीर्यमुपाश्रित्य प्रतिष्ठाकाङ्क्षिता मया ताविमौ देहनाशाय प्रसुप्तौ पुरुषर्षभौ। जीवन्नद्य विपन्नोऽस्मि नष्टराज्यमनोरथः प्राप्तप्रतिज्ञश्च रिपुः सकामो रावणः कृतः। एवम् विलपमानन्तम् परिष्वज्य विभीषणम् सुग्रीवः सत्त्वसम्पन्नो हरिराजो ब्रवीदिदम्। राज्यम् प्राप्स्यसि धर्मज्ञ लङ्कायाम् नेह संशयः। रावणः सह पुत्रेण स्वकामम् नेह लप्स्यते। गरुडाधिष्ठिता वेता बुभौ राघवलक्ष्मणौ त्यक्त्वा मोहम् वधिष्येते सगणम् रावणम् रणे। तमेवम् सान्त्वयित्वा तु समाश्वास्यतु राक्षसम् सुषेणम् श्वशुरम् पार्श्वे सुग्रीवस्तमुवाचः। सह शूरैर्हरिगणैर्लब्धसंज्ञावरिन्दमौ गच्छ त्वम् भ्रातरौ गृह्य किष्किन्धाम् रामलक्ष्मणौ। अहम् तु रावणम् हत्वा सपुत्रम् सह बान्धवम् मैथिलीमानयिष्यामि शक्रो नष्टामिव श्रियम्। श्रुत्वैतद्वानरेन्द्रस्य सुषेणो वाक्यमब्रवीत्। देवासुरम् महायुद्धमनुभूतम् पुरातनम् तदा स्मदानवा देवाञ्छरसंस्पर्शकोविदान् निजघ्नुः शस्त्रविदुषश्छादयन्तो मुहुर्मुहुः। तानार्तान्नष्टसंज्ञांश्च गतासूंश्च बृहस्पतिः विद्याभिर्मन्त्रयुक्ताभिरोषधीभिश्चिकित्सति। तान्यौषधान्यानयितुम् क्षीरोदम् यान्तु सागरम्। जवेन वानराः शीघ्रम् सम्पातिपनसादयः हरयस्तु विजानन्ति पार्वती ते महौषधी। सञ्जीवकरणीम् दिव्याम् विशल्याम् देवनिर्मिताम्
चन्द्रश्च नाम द्रोणश्च क्षीरोदे सागरोत्तमे अमृतम् यत्र मथितम् तत्र ते परमौषधी तौ तत्र विहितौ देवैः पर्वतौ तौ महोदधौ अयम् वायुसुतो राजन् हनूमांस्तत्र गच्छतु एतस्मिन्नन्तरे वायुर्मेघाश्चापि सविद्युतः पर्यस्य सागरेतोऽयम् कम्पयन्निव पर्वतान् महता पक्षवातेन सर्वद्वीपमहाद्रुमाः निपेतुर्भग्नविटपाः सलिले लवणाम्भसि अभवन्पन्नगास्त्रस्ता भोगिनस्तत्र वासिनः शीघ्रम् सर्वाणि यादांसि जग्मुश्च लवणार्णवम् ततो मुहूर्ताद् गरुडम् वैनतेयम् महाबलम् वानराददृशः सर्वे ज्वलन्तमिव पावकम् तमागतमभिप्रेक्ष्य नागास्ते विप्रदुद्रुवुः यैस्तुतौ पुरुषौ बद्धौ शरभूतैर्महाबलैः ततः सुपर्णः काकुत्स्थौ स्पृष्ट्वा प्रत्यभिनन्द्य च विमवर्ष च पाणिभ्याम् मुखे चन्द्रसमप्रभे वैनतेयेन संस्पृष्टास्तयोः संरुरुहुर्वृणाः सुवर्णे च तनोः स्निग्धे तयोराशु बभूवतुः तेजो वीर्यम् बलम् चौज उत्साहश्च महागुणाः प्रदर्शनम् च बुद्धिश्च स्मृतिश्च द्विगुणातयोः तावुत्थाप्य महातेजा गरुडो वासवोपमौ उभौ च सस्वजे हृष्टो रामश्चैनमुवाचः भवत्प्रसादाद्व्यसनम् रावणिप्रभवम् महत् उपायेन व्यतिक्रान्तौ शीघ्रम् च बलिनौ कृतौ यथा तातम् दशरथम् यथाजम् च पितामहम् तथा भवन्तमासाद्य हृदयम् मे प्रसीदति को भवान् रूपसम्पन्नो दिव्यस्रगनुलेपनः वसानो विरजे वस्त्रे दिव्याभरणभूषितः तमुवाच महातेजा वैनतेयो महाबलः पतत्रिराजः प्रीतात्मा हर्षपर्याकुलेक्षणम् अहम् सखा ते काकुत्स्थः प्रियः प्राणो बहिश्चरः गरुत्मानिह सम्प्राप्तो युवयोः साह्यकारणात् असुरा वा महावीर्या दानवा वा महाबलाः सुराश्चापि स गन्धर्वाः पुरस्कृत्य शतक्रतुम् नेमम् मोक्षयितुम् शक्ताः शरबन्धम् सुदारुणम् मायाबलादिन्द्रजिता निर्मितम् क्रूरकर्मणा एते नागाः काद्रवेयास्तीक्ष्णदंष्ट्राविशोल्बणाः रक्षो मायाप्रभावेन शरभूतास्त्वदाश्रयाः सभाग्यश्चासि धर्मज्ञ राम सत्यपराक्रमा लक्ष्मणेन सह भ्रात्रा समरे रिपुघातिना इमम् श्रुत्वा तु वृत्तान्तम् त्वरमाणोऽहमागतः सहसैवावयोः स्नेहात् सखित्वमनुपालयन् मोक्षितौ च महाघोरादस्मात् सायकबन्धनात् अप्रमादश्च कर्तव्यो युवाभ्याम् नित्यमेव हि प्रकृत्या राक्षसाः सर्वे सङ्ग्रामे कूटयोधिनः शूराणाम् शुद्धभावानाम् भवतामार्जवम् बलम् तन्न विश्वसनीयम् वो राक्षसानाम् रणाजिरे एतेनैवोपमानेन नित्यम् जिह्वाहि राक्षसाः एवमुक्त्वा तदा रामम् सुपर्णः स महाबलः परिष्वज्य च सुस्निग्धमाप्रष्टुमुपचक्रमे सखे राघव धर्मज्ञ रिपूणामपि वत्सल अभ्यनुज्ञातुमिच्छामि गमिष्यामि यथा सुखम् न च कौतूहलम् कार्यम् सखित्वम् प्रति राघव कृतकर्मारणे वीर सखित्वम् प्रतिवेत्स्यसि बालवृद्धावशेषाम् तु लङ्काम् कृत्वा शरोर्मिभिः रावणम् तु रिपुम् हत्वा सीताम् त्वमुपलप्स्यसे इत्येवमुक्त्वा वचनम् सुपर्णः शीघ्रविक्रमः रामम् च नीरुजम् कृत्वा मध्ये तेषाम् वनौकसाम् प्रदक्षिणम् ततः कृत्वा परिष्वज्य च वीर्यवान् जगामाकाशमाविश्य सुपर्णः पवनो यथा नीरुजौ राघवौ दृष्ट्वा ततो वानरयूथपाः सिंहनादम् तदा नेदुर्लाङ्गूलम् दुधुवुश्च ते
ततो भेरीः समाजघ्नुर्मृदङ्गांश्चाप्यवादयन् दध्मुः शङ्खान् सम्प्रहृष्टाः क्ष्वेलन्त्यपि यथा पुरम् अपरे स्फोट्य विक्रान्ता वानराणगयोधिनः द्रुमानुत्पाट्य विविधांस्तस्थुः शतसहस्रशः विसृजन्तो महानादांस्त्रासयन्तो निशाचरान् लङ्काद्वाराण्युपाजग्मुर्योद्धुकामाः प्लवङ्गमाः तेषाम् सुभीमस्तु मुलो निनादो बभूव शाखा मृगयूथपानाम् क्षये निदाघस्य यथा घनानाम् नादः सुभीमो न दतान्निशीथे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 50 सर्गः।